वेलकम टू ईपीजी पाठशाला प्रोजेक्ट। भवतां सर्वेषां ईपीजी पाठशाला परियोजनायां स्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः। अहं राष्ट्रीयसंस्कृतसंस्थानस्य वेदव्यासपरिसरे अतिथिप्राध्यापकरूपेण व्याकरणविभागे कार्यरतः अस्मि। इदानीं भट्टोजीदीक्षित विरचित प्रौढमनोरमाख्ये ग्रंथे उपदेशे अजनुनासिकयित् इति सूत्रे उपदेश शब्दार्थ विचारः इत्यमुं विषयम् अधिकृत्य भवद्भ्यः सर्वेभ्यः प्रतिपादयामि। अस्मिन् पाठ्यांशे मुख्याः विषयाः वर्तन्ते। उपदेशे अजनुनासिकयित् इति सूत्रे उपदेश शब्दार्थ ज्ञानम्, उपदेश शब्दः भावगयन्तो वा उत करणगयन्तो वा, करणगयन्तत्वपक्षः नोपपद्यते इति दीक्षितमतस्य विवरणम्। तृतीयः विषयः भवति उपदेशने इति वक्तव्यम् इति वार्तिककारमतं। तत्र करणव्युत्पत्तिः आश्रयणीया, घयन्तोपदेश शब्देपि संगच्छते स च करणव्युत्पत्तिः इति भाष्यमत समर्थनपर शब्दरत्नकारमत विवरणम्। अन्येषु सूत्रेषु श्रूयमानः उपदेश शब्दः भावगयन्तो वा करणगयन्तो वा इति इमान् विचारान् सर्वान् अत्र प्रतिपादयामि। उपदेशे अजनुनासिकयित् इति सूत्रम्। इदं सूत्रम् इत्संज्ञां विदधाति। शास्त्रोपदेशे करणभूतेषु धात्वादिषु श्रूयमाणानाम् अनुनासिकाज्वर्णानाम् इत्संज्ञां विदधाति। ततः परं वर्तते हलन्त्यमिति सूत्रम्। तस्मिन् सूत्रे उपदेश अजनुनासिक इत्यस्मात् सूत्रात् उपदेशे इति पदं च अनुवर्तते। तेन सूत्रेण उपदेशे विद्यमानानाम् अन्तिमहल्वर्णानाम् इत्संज्ञा च भवति। एवं च अस्मादेव सूत्रात् उपदेश इति पदं हलन्त्यमित्यत्र अनुवर्तते। एवं च सूत्रद्वयेपि वर्तमानः उपदेशशब्दः कमर्थं प्रतिपादयति इति विचारः अत्र क्रियते। अत्र सूत्रे उक्तः उपदेशशब्दः उप इति उपसर्गपूर्वकात् दिशिर् उच्चारणे धातोः घञ् प्रत्यये कृते निष्पन्नः वर्तते। अत्र सूत्रे उक्तस्य उपदेशशब्दस्य शास्त्रोपदेशकरणभूतानि धात्वादीनि शब्दस्वरूपाणि अर्थः। परन्तु अस्य उपदेशशब्दस्य शब्दमर्यादया न उपदेशकरणार्थकत्वम्। यतः धातोः कृतस्य घञ् प्रत्ययस्य पाणिनिना केनापि सूत्रेण करणार्थे अभिधानात् तस्मिन् अर्थे घञ् प्रत्ययस्य प्रसक्त्यभावः। ल्युट् प्रत्यय एव करणार्थे विहितः पाणिनिना वर्तते। अतः वार्तिककृता चोदितम् उपदेशने इति वक्तव्यम् इति। भाष्यकारेण तु उपदेशशब्दं घयन्तमेव करणार्थप्रतिपादकः भवति इति कृत्वा वार्तिककारेण यदुक्तम् उपदेशने इति वक्तव्यमिति तद्वार्तिकं च प्रत्याख्यातम्। इत ऊर्ध्वम् अस्मिन् विषये इतोपि विश्लेषेण पश्यामः। उपदेशे अजनुनासिक इति सूत्रेण उपदेशे श्रूयमाणानाम् अनुनासिकाज्वर्णानाम् इत्संज्ञा विहिता। हलन्त्यमिति सूत्रेपि उपदेशे इति पदम् अनुवर्तते। एवञ्च उभयत्रापि सूत्रे उपदेशे इति पदेन धातुसूत्रागमप्रत्ययादेशाः ये शास्त्रोपदेशे करणभूताः ते गृह्यन्ते। एवञ्च धात्वादिषु श्रूयमाणानाम् अनुनासिकाज्वर्णानाम् एवं अन्तिमहल्वर्णानां च इत्संज्ञा आभ्यां सूत्राभ्यां सिद्धा भवति। परन्तु उपदेशशब्दस्य शब्दशक्त्या उपदेशनकरणभूतः अर्थो न, अपितु उपदेशनम् इत्येव अर्थः, अर्थात् उपदेशक्रिया इत्येव अर्थः। एवं सति उपदेशशब्दस्य उपदेशकरणे वक्तव्ये लक्षणाश्रयणीया वर्तते। एवं च लक्षणाश्रयणेन धात्वादिषु श्रूयमाणानाम् अनुनासिकाज्वर्णानाम् एवं हल्वर्णानाम् अन्तिमहल्वर्णानां च इत्संज्ञा सिद्ध्यति। किमत्र लक्षणाश्रयणमुचितम् उत उपदेशशब्दे करणसाधनाश्रयणमुचितम् इति विचारः अत्र अग्रे क्रियते।
उप इत्युपसर्गपूर्वकात् दिशिर् उच्चारणे इत्यस्मात् धातोः पदरुज विषस्पृशो घञ् इत्यस्मात् सूत्रात् घञ् इत्यनुवर्तमाने भावे इति सूत्रेण भावे वक्तव्ये घञ् प्रत्ययो विहितः पाणिनिना। भावो नाम धात्वर्थ व्यापारः तथा च धात्वर्थ व्यापारे वक्तव्ये घञ् प्रत्ययो विधीयते भावे इति सूत्रेण। एवं च उपदेश शब्देपि तेनैव सूत्रेण घञ् प्रत्ययो भवति उपदेश शब्दश्च निष्पद्यते। तेन उपदेश शब्दस्य आद्योच्चारणम् इत्यर्थः लभ्यते। आद्यमुच्चारणम् आद्योच्चारणमिति अत्र कर्मधारय समासः बोध्यः। एवं च आद्योच्चारणार्थक उपदेश शब्दस्य आद्योच्चारण विषये लक्षणा तथा च उपदेशे अजनुनासिकैत इति सूत्रस्य आद्योच्चारण विषयभूतो यो अज्वर्णः अनुनासिकः सः इत्संज्ञको भवति इत्यर्थः सिद्धः। इत ऊर्ध्वम् अग्रे उपदेश शब्दे कर्णघयन्तत्वं नोपपद्यते। करणार्थे घञ् प्रत्ययः नोपपद्यते, भावे एव घञ् प्रत्ययो भवति इति व्यवस्थाप्यते। उपदेश शब्दे भावे इति सूत्रेण भावे अर्थे घञ् प्रत्ययो विहितः, स एव उचितः भाति। तत्र करणार्थे घञ् प्रत्ययः भवितुमेव नार्हति। यद्यपि पदरुज विषस्पृशो घञ् भावे अकर्तरिचकारके संज्ञायाम् इत्येवमादिभिः बहुभिः सूत्रैः घञ् प्रत्ययो विहितः दृश्यते, तथापि करणार्थे घञ् प्रत्ययः अकर्तरिचकारके संज्ञायाम् इति सूत्रेणैव विधेयः। कर्तृभिन्ने कारके घञ् स्यादिति तस्य सूत्रस्य अयमर्थः। परन्तु उपदेश शब्दे तेन सूत्रेण अकर्तरिचकारके संज्ञायाम् इति सूत्रेण घञ् प्रत्ययः नैव संभवति। करणार्थे घञ् प्रत्ययस्य अपवादतया करणाधिकरणयोश्च इति सूत्रेण गयं बाधित्वा ल्युट् प्रत्ययः प्रसज्येत। अतः घञपवादः ल्युट् प्रत्ययः कश्चन जागरूकः अस्ति इति कारणात् यदि उपदिश्यते अनेन इति करणवित्पत्तिः आश्रीयते तर्हि घञ् प्रत्ययो भवितुं नार्हति, अपितु ल्युट् प्रत्ययः एव कर्तव्यः। तथा च उपदेशने इति शब्दः स्यात्। सूत्रे तु उपदेश शब्द एव वर्तते। उपदेश शब्दश्च घयन्तः। घयन्तश्चेत् करणार्थे घञ् प्रत्ययः भवितुं नार्हति। अतः अत्र उपदेश शब्दः कर्णघयन्तो नास्ति इति व्यवस्थितं भवति। अस्तु, उपदेश शब्दे करणार्थे घञ् प्रत्ययो मास्तु, करणार्थे घ प्रत्ययेन अभीष्ट साधन प्रयासः इत ऊर्ध्वं क्रियते, तत् खण्डनं च अत्र प्रतिपाद्यते। उपसर्गपूर्वकात् दिशिरुच्चारणे धातोः करणार्थे घञ् प्रत्ययस्य अप्रसक्तौ अपि घ प्रत्यये कृते उपदेश शब्दः निष्पन्नो भवति। एवं च एवं निष्पन्नस्य उपदेश शब्दस्य करणवित्पत्तिः संभवति इति आक्षेपः क्रियते। करणार्थे घ प्रत्ययः पुंसि संज्ञायां घः प्रायेण इति सूत्रेण संभवति इति चेत् न, यतः सूत्रे अस्मिन् संज्ञायाम् इति पदम् उपात्तं दृश्यते। एवं च सूत्रेण अनेन संज्ञायां वक्तव्यायाम् एव प्रायेण घ प्रत्ययो भवति इति कथनेन उपदेश शब्दे करणार्थे घञ् प्रत्ययः भवितुं नार्हति, यतः उपदेश इत्येतत् न कस्यापि संज्ञा। अतः नात्र घ प्रत्यय प्रसक्तिः। घ प्रत्ययः प्रायेण संज्ञायां भवति इति व्याख्याने तु क्वचित् असंज्ञायामपि घ प्रत्ययः प्रसज्येत। एवं सति उपदेश इत्येतस्य असंज्ञात्वेपि अत्र घ प्रत्ययः संभवति इति चेत् न। घ प्रत्ययः प्रायेण संज्ञायां भवति इति व्याख्यानं तु अत्र नोचितम्। न ह्युपाधेरुपाधिर्भवति इति न्यायमाश्रित्य घ प्रत्ययः प्रायेण संज्ञायाम् इत्यस्य व्याख्यानस्य भाष्यकारेण दूषितत्वात्। अतः न ह्युपाधेरुपाधिर्भवति इति न्यायमाश्रित्य प्रायेण इत्येतद् संज्ञायाम् इत्यस्य विशेषणं भवितुं नार्हति। यतोहि संज्ञायाम् इत्येतत् स्वयं विशेषणं, विशेषणान्तरयोगो न इति कारणात् प्रायेण संज्ञायाम् इत्ययमर्थः युक्तो न भवति। अतः करणार्थे घ प्रत्ययः सिद्ध्यति इति वक्तुं न शक्यते। अस्तु, न ह्युपाधेरुपाधिर्भवति इति न्यायः कथं सिद्धः इति चेदुच्यते। गुणप्रधानसन्निधौ प्रधानस्य विशेषणे साकाङ्क्षत्वे गुणे तस्य अन्वयः अयुक्तः इति कारणवशात् सिद्धोऽयं न्यायः।
एवं च क्वचित् असंज्ञायामपि घ प्रत्ययो न भवति। अतः उपदेश इत्येतद् न संज्ञा, अतः नात्र घ प्रत्ययेन निर्वाहः। एवं इतोपि प्रकारान्तरेण अत्र करणार्थे घ प्रत्ययम् आशंकते। नापि हलश्च इति सूत्रेण घापवादतया विधीयमान घञ् प्रत्ययेन निर्वाहः। अत्र घ प्रत्ययं बाधित्वा हलश्च इति सूत्रेण घञ् प्रत्ययो विधीयते। हलन्तात् धातोः घञ् प्रत्ययो विधीयते करणार्थे। तर्हि तेन सूत्रेण हलश्च इति सूत्रेण पुनः अत्र करणार्थे घञ् प्रत्ययः उपपद्यते एव इति चेत् न। हलश्च इत्यस्मिन् सूत्रेपि संज्ञायाम् इत्यस्य अनुवृत्तिरस्ति। अतः हलश्च इति सूत्रेण विधीयमान घञ् प्रत्ययोऽपि संज्ञायामेव प्रवर्तते इति कारणात् उपदेश इत्येतस्य असंज्ञात्वात् तत्र हलश्च इति सूत्रेणापि करणार्थे घञ् प्रत्ययः दुर्लभ एव। पुनः अत्र आशंका क्रियते, अस्तु हलश्च इति सूत्रेण घञ् प्रत्ययो मास्तु, खनो घच इति सूत्रेण विधीयमान घ प्रत्ययेन निर्वाहो भवति, अयम् उपदेश शब्दः निष्पन्नो भवति इति चेत् तदपि न। खनो घच इति सूत्रेण खण् धातोरेव घ प्रत्ययो विहितः। तथापि घ प्रत्ययस्य गित्वफलस्य खण् धातौ अनुपलम्भात् घ प्रत्ययस्य घित्व सामर्थ्यात् तत्फल संपादनाय अन्येभ्योऽपि धातुभ्यः घ प्रत्ययो भवति इति भाष्ये उक्तम्। एवं सति तद्भाष्याधारेण दिशि धातोरपि घ प्रत्ययः उपपादयितुं शक्यते करणार्थे इति चेत्, तथा च उपदेश शब्देपि खणो घच इति सूत्रेण करणार्थे घ प्रत्यय निर्वाहः संभवति इति चेत् न। घ प्रत्ययस्य गित्वफल संपादनाय यद्यपि खण् धातु व्यतिरिक्तेभ्यः अपि धातुभ्यः घ प्रत्ययो भवति इति भाष्यात् प्रतीयते, तथापि खण् धातु व्यतिरिक्ते यस्मिन् धातौ घित्वफलं दृश्यते तस्मादेव धातोः खण् व्यतिरिक्तात् धातोः घ प्रत्ययो वक्तव्यः। एवं च दिशि धातुः यद्यपि खण् धातु व्यतिरिक्तः परन्तु तत्र घित्वफलस्य कस्याप्यदर्शनात् न ततः घ प्रत्ययः भवति। किंच तयोरेव कृत्यक्तकलर्थाः इति सूत्रेण यद्यपि कृत्यप्रत्ययाः भावकर्मणोरेव विहिताः तथापि स्नानीयं चूर्णम् इत्यादौ यथा अनीयर् प्रत्ययः करणार्थे बाहुलकात् दृष्टः तथा उपदेश शब्दे च करणार्थे घञ् प्रत्ययः भवतु इत्याशंकापि नोचिता। बाहुलकत्वेन घञ् प्रत्ययाश्रयणम् अगत्यामेव भावे घञ् प्रत्ययस्य उपदेश शब्दे संभवात् अगतिगतिरपि अत्र नास्ति इति कारणात् अत्र बाहुलकत्वेन घञ् प्रत्ययोऽपि नोपपद्यते। तथा च करणार्थे घञः असंभवादेव प्रक्रिया शब्दे च करणवित्पत्तिः न संभवति, तत्रापि ल्युटा भाव्यम्। अतएव वार्तिककृता वार्तिकमुक्तम् अजभ्यां स्त्रीखलनाः स्त्रियाकलनौ उत्प्रतिषेधेन इति। अच् प्रत्ययात् अप्रत्ययाच्च स्त्र्यर्थक कलर्थक ल्युट् प्रत्ययाः विप्रतिषेधेन बाधकाः भवन्ति। स्त्र्यर्थक प्रत्ययात् कलर्थक प्रत्ययः ल्युट् च बाधको भवति। अतः करणार्थे घञ् प्रत्ययः नैव संभवति, अवश्यं ल्युटा बाध संभवात्। करणार्थे तु उपदेशने इत्येव रूपं स्यात्, परन्तु सूत्रे उपदेश इति हि श्रूयते, तेन उपदेश शब्दे करणार्थे प्रत्ययो नैव संभवति। अतः तत्र भावे एव प्रत्ययो न्यायः ज्ञेयश्च। तथा च उपदेश शब्दस्य आद्यमुच्चारणमित्येव अर्थः उचितः। तथा च उपदेश ऋणासिक इत्यस्मिन् सूत्रे तस्य शब्दस्य उपदेश आद्योच्चारण विषय भूते लक्षणा वक्तव्या। तथा च आद्योच्चारण विषय भूतो यो अज्वर्णः अनुनासिकः तस्य इत्साम्या भवति इत्येव अर्थः उपदेश ऋणासिक सूत्रात् सूत्रस्य वक्तव्यः इत्यायाति। अत्र प्राचीनानां मतम् अत्र खण्ड्यते। उपदेश शब्दस्य यौगिकत्व रूढत्वयोः खण्डनपूर्वकम् आद्योच्चारणार्थकत्व व्यवस्थापनं क्रियते। इदं प्राचीनानां मतं भवति। उपदेश शब्दः यौगिकः अथवा रूढः इति पक्षद्वयं प्राचीनानाम् उपस्थाप्य तस्य खण्डनम् अत्र क्रियते। उपदेश शब्दस्य यौगिकत्व रूढत्व पक्ष यत्तुकार मत निरूपणम् इत अग्रे क्रियते। कैश्चित्तु उपदेश शब्दार्थः निरूपितः तस्य अयुक्तत्व विचारः अत्र प्रस्तूयते। अथ प्राचीनानां मतम् धातुसूत्र गणोणादि वाक्यलिंगानुशासनम् आगम प्रत्ययादेशाः
उपदेशाः प्रकीर्तिताः इति केचन आह। तेषाम् अयम् अभिप्रायः उपदेशशब्दः येषु अर्थेषु रूढः इति। उपदिश्यते असौ इति कर्मव्युत्पत्त्या धात्वागमप्रत्ययादेशानाम् उपदेशवाच्यत्वम् उपदिश्यते अनेन इति करणव्युत्पत्त्या अन्येषाम् उपदेशवाच्यत्वम् इति उपदेशशब्दोऽयं यौगिकः। अर्थात उपदेशशब्दोऽयं यौगिकः इति पक्षे कर्मव्युत्पत्त्या एवं करणव्युत्पत्त्या च उपदेशशब्दः धात्वादिबोधकः एवं रूढत्वपक्षे अवयवार्थशक्तिम् अनपेक्ष्यैव सुतरां धात्वादिबोधकः भवति इति। तद् असत् उपदेशशब्दस्य सम्यात्वनिरासः क्रियते इत ऊर्ध्वं। प्राचीनानां मतमिदस्ति उपदेश इत्येतत् सम्या रूढोऽयं शब्दः इति। अर्थात् सम्या इयम् इति अभिप्रायः प्राचीनानां, तदसत् तस्य खण्डनम् इत ऊर्ध्वं क्रियते। उपदेश इत्येतत् न धात्वादीनां सम्या। शास्त्रकारैः भाष्यकारादिभिः सम्यात्वेन तस्य अनुक्तत्वात् अस्य शब्दस्य असम्यात्वादेव पुंसि संज्ञायां घप्रायेण इति घप्रत्ययो नास्ति इति भाष्ये उक्तम्। अन्यथा तत्रापि करणार्थे एव घप्रत्ययेन उपदेशशब्दस्य निष्पत्ति संभवात्। भाष्यकारादिभिः अस्य सम्यात्वे अनङ्गीकृतेपि अस्मदादिकृतसम्यात्वमपि अस्य न सम्भवति। अस्मदादिकृतसंज्ञायाः शास्त्रव्यवस्थापकत्वे अतिप्रसङ्गः स्यात्। यस्मिन् कस्मिंश्चित् बालकविशेषे संकेतिते रघुनाथशब्दे पूर्वपदात् संज्ञायामणः इति सूत्रेण नस्रणत्वं स्यात्। रघुनाथशब्दस्यापि बालकविशेषे उपदिष्टत्वात्। अतः उपदेश इत्येतस्य न अस्मदादिकृतसंज्ञात्वं स्वीकर्तुं योग्यः। किञ्च उपदेश इत्यस्य संज्ञात्वे आम् प्रत्ययस्य मकारस्य इत्संज्ञा परित्राणार्थं तस्य अदन्तत्वकथनपरभाष्यं च असङ्गतं स्यात्। कास् प्रत्ययादाममन्त्रे लिटि इत्यादिभिः सूत्रैः आम् प्रत्ययो विधीयते। तस्य मकारस्य हलन्त्यमिति सूत्रेण इत्संज्ञा प्राप्ता दृश्यते। अतः तद्वारणाय तत्प्रत्ययस्य अकारान्तत्वमुक्तं भाष्यकृता। अस्य अकारान्तत्वे अस्य अकारान्तत्वात् तत्र विद्यमानस्य अकारस्य इत्संज्ञालोपयो कृतयोः तस्मिन् आमि अकारलोपोत्तरमपि उपदेशसंज्ञायाः अव्यपगमात् पुनः मकारस्य उपदेशान्त्यं हलित् स्यादित्यर्थकेन हलन्त्यमिति सूत्रेण इत्संज्ञा अवश्यं भवत्येव। तर्हि अस्य अकारान्तत्वकल्पनं विफलं स्यात्। किञ्च प्रत्ययविधौ सर्वत्र पञ्चम्यन्तस्य पदस्य श्रवणात् श्रूयमानं पञ्चम्यन्तं पदं तस्मादित्युत्तरस्य इति सूत्रबलेन विधेयकोटिप्रविष्टं प्रथमान्तपदोपस्थाप्यं प्रत्ययं षष्ट्यन्तत्वेन परिकल्पयति। एवं सति गुप्तिच्किद्भ्यः सन् इत्यत्रापि सन् इति प्रथमान्तस्य षष्ठीप्रकल्पकत्वे गुप्तिच्किद्भ्यः परस्य सनः सनेव स्यादित्यर्थसम्भवे आदिष्टस्य सनः उपदेशत्वाभावात् तन्नकारस्य इत्संज्ञा न स्यादिति भाष्यकैयटोक्तम् असङ्गतं च स्यात्। अस्मन्मते तु उपदेशशब्दस्य आद्योच्चारणार्थकत्वमेव। तेन आमः इति अकारान्तस्यैव आद्योच्चारणविषयभूतोपदेशपदवाच्यत्वम्। अतः तस्य अदन्तत्वपक्षे तत्र अकारलोपोत्तरम् आम् इत्यस्य आद्योच्चारणविषयत्वाभावात् न तत्र मकारलोपप्राप्तिः। अपि च आदिष्टस्यापि सनः च आद्योच्चारणविषयत्वात् तस्यापि उपदेशपदार्थाक्षयात् तत्र सनः नकारस्य इत्संज्ञा भवत्येव, लोपश्च भवत्येव। किञ्च उपदेशशब्दस्य सम्यात्वे तु न धातुलोप आर्धधातुके इति सूत्रभाष्यकैयटविरोधश्च जायते। तत्र हि लुञ् पुञ् इत्यादीनाम् अनुबन्धविनिर्मुक्तस्य अर्थात् अनुबन्धलोपोत्तरम् अवशिष्ट लूपू इत्यस्य धातुसंज्ञा भवति इत्युक्तम्। उपदेश इत्येतद् धात्वादीनां संज्ञा यदि स्यात् तदा उपदेश धातुसंज्ञयोः समकालावस्थानात् उपदेशावस्थायाम् अनुबन्धलोपोत्तरम् अनुबन्धविनिर्मुक्तस्य धातुसंज्ञा भवति इति कैयटकथनम् असङ्गतमेव भाति। अतः उपदेश इत्येतत् न धात्वादीनां संज्ञा। अत्र धातुसूत्रगणोणादि इत्यस्मिन् वाक्ये
सूत्रशब्द साहचर्यात् धात्वागम प्रत्ययादि शब्देन तद्बोधक पाणिन्युच्चरित आनुपूर्विकानामेव ग्रहणम् इत्यदि स्वीक्रियते। तेषां धात्वादि व्यवहारस्तु भाविसंज्ञा विषय घटितत्वेन धातुपाठः इत्यादि व्यवहारवत् इति यदा आक्षेपः क्रियते तदसत् भवति। एवं सति उपदेश शब्दस्य आद्योच्चारणार्थकत्वे एव पर्यवसानं स्यात्। एवं सति उपदेश शब्दस्य सम्यात्वकल्पनम् एव असंगतं भाति। किंच उपदेश शब्दस्य सम्यात्वे ग्वसोरेद्धौ अभ्यासलोपश्च इत्यस्मिन् सूत्रे अभ्यासलोपस्य सर्वादेशत्व संपादनं लोपशिष् इति द्विशकारक निर्देशेन उत्तरवर्तिनः शकारस्य इत्संज्ञया लोपस्य शित्वमादाय कृतम्। यदि उपदेश इत्येतत् संज्ञा स्यात् तर्हि लोपस्य तत्संज्ञित्वाभावात् शकारस्य इत्संज्ञायाः प्रसक्तेरेव अभावात् इत्संज्ञया शित्वमादाय लोपस्य सर्वादेशत्व संपादनमेव असंगतं भवति। अतः पूर्वोक्ताभिः युक्तिभिः उपदेश इत्येतत् न संज्ञा इति स्पष्टं प्रतीयते। तथा च पूर्वोक्ताभिः युक्तिभिः उपदेश इत्येतत् संज्ञा भवितुं नार्हति। अतः उपदेश शब्दस्य रूढत्वं खण्डितम् अत्र। उपदेश शब्दस्य यौगिकत्वं निरस्यते इत ऊर्ध्वम्। उपदेश शब्दोऽयं न यौगिकः। योगस्य पुरस्कारे तु परिगणनस्य वैयर्थ्यमेव भवति। उपदेश शब्दः करणवित्पत्त्या धात्वादिबोधकः इति, कर्मवित्पत्त्या आगमादिबोधकः इति वैलक्षण्यमित् प्रदर्शितम् अत्र नास्ति किंचित् प्रमाणम्। किंच हलन्त्यमित्यादि सूत्राणाम् उपदेशता प्रयोजक धातुत्वादिरूप उपाद्यवच्छिन्न समुदायान्त्यं हल् इत्यर्थ प्रतिपादक स्वग्रंथ विरोधश्च। यतः सकृदुच्चरितस्य शब्दस्य एकवित्पत्त्या एव एकार्थकत्वं न तु वित्पत्तिद्वय संभवः एकस्मिन् शब्दे। तेन उपदेशतायाः प्रयोजकत्वम् उपदेशकरणत्वं वा इति वक्तव्यम्, उपदेशकर्मत्वं वा वक्तव्यम्। तत् उभयं तु युगपत् वक्तुं न शक्यते। एवं सति अन्यतरस्य असंग्रहः स्यात्। किंच घ्वसोरेद्धौ अभ्यासलोपश्च इत्यस्मिन् सूत्रे लोपशिष् इति द्विशकारक निर्देशेन उत्तरवर्तिनः शकारस्य इत्संज्ञया लोपश्च न संभवेत्। अपि च आदेश उपदेशेषिति उपदेशत्वतः इत्यादिषु सूत्रेषु यत्र उपदेश शब्द श्रूयते तत्र आद्योच्चारणस्यैव उपदेश शब्दार्थतया भाष्ये प्रतिपादनात् नायम् उपदेश शब्दः यौगिकः। अतः उपदेश शब्दोऽयं न रूढः नापि यौगिकः। तर्हि उपदेश शब्दस्य आद्योच्चारणमित्येव अर्थः वक्तव्यः। तत्र भावे एव घञ् प्रत्ययः वक्तव्यः इति दीक्षितमतम् एतावत्पर्यन्तं निरूपितम्। इत ऊर्ध्वम् उपदेश शब्दे करणघयन्तत्व समर्थनम्, उपदेश शब्दस्य आद्योच्चारणार्थकत्वे उपदेश शब्दे लक्षणाश्रयणीया इति गौरवम् इत्येतद् अधिकृत्य शब्दरत्नमतकारस्य व्यवस्थापनम् अत्र क्रियते। उपदेशजनुनासिक इति सूत्रे उपदेश शब्दस्य आद्योच्चारणार्थकत्वे लृटसद्वा निष्ठा इत्यादि सूत्रविहित प्रत्ययानाम् उपदेशवाच्यत्वं न सिद्ध्यति। कारणं किमिति चेत् तत्र सूत्रे शत्रुशाणचोः तक्तवतोः वा आद्योच्चारणत्वाभावात्। तक्तवतु निष्ठा लटः शत्रुशाणचौ अप्रथमा समानाधिकरणे इत्यादिषु सूत्रेषु एव तयोः प्रथमम् उच्चारणात् अस्मिन् सूत्रे शत्रुशाणचोः आद्योच्चारणत्वाभावात् लृटसद्वा इति सूत्रेण अथवा निष्ठा इति सूत्रेण गृहीतानाम् एतेषां प्रत्ययानाम् अवयवभूतानाम् अज्वर्णानां वा अन्तिम हल्वर्णानां वा इत्संज्ञा भवितुं नार्हति। एवं सति तेषु प्रत्ययेषु ऋकार चकार ककाराणाम् इत्संज्ञा न स्यात्। किंच उपदेशे अजनुनासिक इति सूत्रे भाष्ये उपदेशे इति किम् इति प्रश्नं समुद्भाव्य अभ्र आ अटितः इत्यादौ निरनुनासिकस्य आङः आङोनुनासिकश्छन्दसि इति सूत्रेण आकारस्य स्थाने सानुनासिके आकारे कृते सूत्रे अस्मिन्
उपदेशपदाभावे तस्य आदिष्टस्य अनुनासिकस्य आकारस्यापि इत्संज्ञा स्यात् इति दोषः प्रदर्शितः। ततः पश्चात् उपदिष्टो मे पंथाः उद्दिष्टो मे अनुवाकः इत्यादिभिः लोकव्यवहारैः उद्देशोपदेशयोः परस्परं संकीर्णत्वम् आशंक्य पुनः तत्रैव उपदेशपदसत्त्वेपि अतिव्याप्तिः प्रदर्शिता। एवं च पूर्वोक्त अतिव्याप्त्यव्याप्ति परिहाराय वार्तिककृता उपदेशेऽनुनासिकयित् इति सूत्रं कर्तव्यम् इति उक्तम्। उपदेशने इति शब्दस्य शास्त्रोपदेशकरणभूतानि इत्यर्थः। तत्र उप इत्युपसर्गपूर्वक दिशिरुच्चारणे धातोः करणार्थे ल्युट् प्रत्ययः कृतः। अर्थात् गयं बाधित्वा करणाधिकरणयोश्च इति सूत्रेण ल्युट् प्रत्यये कृते उपदेशने इति शब्दः वार्तिककृता प्रोक्तः दृश्यते। तेन प्रत्ययानाम् उपदेश साधनत्वात् तौसत् निष्ठा इत्यादावपि इत्संज्ञा सूपपन्ना भवति। अब्र आडितः इत्यादौ निरनुनासिक आङ्गः शास्त्रोपदेश साधनत्वात् तत्स्थाने अनुनासिकादेशोत्तरं तस्य शास्त्रोपदेश साधनत्वाभावात् न तत्र इत्संज्ञा इति अतिव्याप्त्यव्याप्ति परिहृते वर्तेते। तथा च उपदेशे इत्यस्य स्थाने उपदेशने इति वक्तव्यम् इति वार्तिककारेण उपदेशेऽनुनासिक इति वक्तव्यम् इति वार्तिकस्य अभिप्रायः। वार्तिककारेण उपदेशे इत्यस्य स्थाने उपदेशने इत्युक्त्वा दोषः परिहृतः, परन्तु भाष्यकृता उपदेश शब्दस्यैव करणसाधनत्वं स्वीकृतम्। प्रश्नः तर्हि समुत्पद्यते मनसि, तर्हि करणार्थे घञ् प्रत्ययः नैव सम्भवति, घञपवादः ल्युट् प्रत्ययः तत्र जागरूकः अस्ति खलु इति। करणार्थे घञ् प्रत्ययः न सम्भवति अपितु ल्युटा एव भाव्यम् इत्याक्षिप्ते कृत्यलिटो बहुलमिति सूत्रे बाहुलकाद् ल्युडभावः उक्तः। तेनैव प्रकारेण करणार्थे घञ् प्रत्ययः च साधितः। तथा च उपदेश शब्दस्य करणवित्पत्तिः प्रदर्शिता भाष्यकृता। तेनैव सर्वोऽपि दोषः परिहृतश्च भवति। एतदेव भट्टोजिदीक्षितेन मूले प्रौढिवादमात्रम् इत्युक्तम्। शब्दरत्नकारैस्तु वार्तिककृदुक्त न्यासीयार्थस्य कथंचित् सूत्रतोऽपि लाभसंभवात् न्यासांतर प्रवृत्तिस्तु वृथा इति प्रौढ्या बोधयितुमेव वादः इति तदर्थं व्याख्याय भाष्यकार मतं समर्थितं वर्तते शब्दरत्नकारैः। किंच उपदेश शब्दस्य आद्योच्चारणार्थकत्वे उच्चारणक्रियायाः पुरुषनिष्ठत्वात् तत्र क्रियायाम् इत्संज्ञाया कथनम् असंगतं स्यादिति उपदेश शब्दस्य आद्योच्चारण विषयभूते शब्दे लक्षणा वक्तव्या इति तस्मिन् पक्षे गौरवमेव वर्तते। अतः अत्र सूत्रे उपदेश शब्दः न आद्योच्चारणार्थकः अपितु करणसाधन एव इति सिद्धान्तितः भाष्यकारेण। स एव विषयः अत्र शब्दरत्नकारेणापि व्यवस्थापितः।